देवहूतिरुवाच अधाप्यजोन्दस्सलिलेशयानं भूतेन्द्रियार्थात्ममयं वपुस्ते गुणप्रवाहं सदशेषबीजं यद्यौ स्वयं यज्जठराब्जजातः स एव विश्वस्य भवान् विधत्ते गुणप्रवाहेण विभक्तवीर्यः सर्गाद्यनीहो विदधाभिसन्धिरात्मेश्वरो तर्क्यसहस्रशक्तिः। सत्त्वं भृतो मे जठरेण नाथ कथं नु अस्योदर एतदासीत् विश्वं युगान्ते वडपत्र एकः शेदे स्म माया शिशुरङ्घ्रिपानः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। त्वं देहतन्द्रः प्रशमाय पाप्मना निदेशभाजां च विभो विभूतये यथावतारास्तव सूकरादयस्तथायमप्यात्मपथोपलब्धये। यन्नामधेयश्रवणानुकीर्तनाद्यल्प्रह्वणाद्यल्स्मरणादपि क्वचित् स्वादोऽपि सद्यः सवनाय कल्पते कुतः पुनस्ते भगवन्नु दर्शनात्। अहो बदशपचोतो गरीयान् यज्जिह्वाग्रे वर्तते नाम तुभ्यं ते पुस्तपस्ते जुहुवुस्सस्नुरार्या ब्रह्मानूचुर्नाम गृह्णन्ति ये ते।